भारतीय दर्शने वयं पश्यामः ईश्वरस्य इच्छया यदा सृष्टेः आरम्भः भवति परमाणुषु अपि गतिशीलता दृश्यते। परमाणवः परस्परं मिलित्वा द्वयणुक् त्रयणुक् एवं कृत्वा सृष्टेः आरम्भः भवति। परमाणु एव मिलित्वा परस्परं स्थूलस्य भूतस्य निर्माणं समग्रस्य व्यक्तस्य जगतः आविर्भावः भवति। तथैव सृष्टि आरम्भकाले भगवान् अथवा प्रकृतिः प्रत्येकस्मै जीवाय एकम् एकं सूक्ष्म शरीरं ददाति। तस्मिन् सूक्ष्म शरीरे वयं यत्किमपि पापपुण्य कार्यं कुर्मः तेषां कर्मणां फलं तत्र सञ्चितं भवति। तस्य च भोगं कर्तुमेव जीवः स्थूल शरीरं गृह्णाति। तदेव सूक्ष्म शरीरम् एक शरीरतः द्वितीय शरीरं तृतीय शरीरम् एवं संसरति इति कृत्वा संसारः तस्य अपरं नाम। तर्हि यथा सूक्ष्म शरीरस्य रचना आदौ एव सृष्टेः आदौ क्रियते तथैव सृष्टेः आदौ प्रत्येकस्य जीवस्य कृते ईश्वरस्य काचित् योजना भवति। सा च योजना मास्टर प्लान इति वदामः। यथा यस्यां कस्याम् अपि संस्थायाम् एकं महद्भूतं किमपि कार्यचिन्तनं भवति, तस्याः कार्ययोजनायाः रचना भवति, तदेव मास्टर प्लान इति उच्यते। तत् मास्टर प्लान तु सामान्य कर्मकराः कदाचित् न अवगच्छन्ति, परन्तु ज्येष्ठाः ये कर्मकराः कर्मचारिणः अधिकारिणः ते समग्रमपि मास्टर प्लान जानन्ति। अस्माकमपि जीवस्य तथैव स्थितिः अस्ति। ईश्वरस्य अस्माकं कृते का योजना अस्ति, किं मास्टर प्लान अस्ति, तद् वयम् अवगन्तुं न शक्नुमः। वर्तमाने यत् प्रचलति तेन सह तु अस्माकं सम्बन्धः भवति। वर्तमान जगति वयं जीवनं कुर्मः, अतीतस्य कदाचित् स्मरणेन ज्ञानं भवति, परन्तु भविष्ये प्रतिक्षणम् अग्रिमे क्षणे किं भविष्यति इति मानवः नैव ज्ञातुं शक्नोति। जीवस्य तादृशी क्षमता नास्ति यत् मम विषये मम भगवतः ईश्वरस्य का योजना अस्ति, का कल्पना अस्ति, ईश्वरः किं वा साधयितुं मत्तः इच्छति, एतद् वयम् अवगन्तुं ज्ञातुं द्रष्टुं वा नैव शक्नुमः। परन्तु निश्चयेन काचित् योजना तु भवत्येव। अन्यथा साहित्ये वयं शृणुमः, मंदोपि मंदबुद्धिजनः अपि प्रयोजनेन विना किमपि कार्यं न करोति, कस्मिन् अपि कार्ये प्रवृत्तः न भवति। यदि मंदः विना योजनां किमपि कार्यं न करोति तर्हि यः नित्य ज्ञानवान् ईश्वरः भगवान् किं सः विना योजनाम् अस्माकं निर्माणं कृतवान् स्यात् वा? नैव। प्रत्येकस्य कृते अस्माकं कृते अपि ईश्वरस्य काचित् महती योजना अस्ति। प्रत्येकेन जीवेन सह तस्य सम्बन्धः अस्ति। ईश्वरस्य तु मनसि यदा कल्पना आगच्छति, इच्छा भवति, तदा एव ब्रह्मांडे परमाणुषु अपि सक्रियता दृश्यते। भूमेः परमाणुरूपं परस्परं मिलित्वा द्वयणुक् त्रयणुक् एवं कृत्वा स्थूल भूमिभागस्य भूतलस्य निर्माणं करोति। परमाणोः अपि सक्रियता ईश्वरस्य इच्छया यदि जायते, किम् अस्माकं मानवानाम् ईश्वरस्य इच्छां विज्ञाय तस्य ज्ञानं प्राप्य अस्मासु सक्रियता न स्यात् वा? निश्चयेन स्यात्। यथा ईश्वरः कल्पनां करोति, एकोऽहं बहुस्याम्, एतादृशी इच्छा जायते, तत्क्षणं परमाणुषु क्रिया दृश्यते, सक्रियता दृश्यते। तथैव वयमपि स्वस्वबुद्ध्या यदि ईश्वरस्य का कल्पना स्यात्, मम विषये भगवतः
का योजना अस्ति यदि किंचित सावधानं बुद्धिपूर्वकं चिंतनं कुर्मः निश्चयेन भगवतः योजना स्फुरति बुद्धौ स्पष्टं भवति तत् यदि किंचित वयं सत्वगुणस्य उद्रेकं स्वजीवने प्राप्नुमः सात्विकी यदा बुद्धिः भवति जीवनं यदा सात्विकं भवति तदा ईश्वरस्य योजना अपि अस्माकं जीवने पुरतः यथा श्यामपट्टे लिखितं सर्वं स्पष्टं ज्ञायते पठितुं शक्यते तथैव ईश्वरेण अस्माकं भविष्यस्य योजना यथा लिखिता अस्ति तथा अस्माभिः पठितुं शक्यते। तन्निमित्तं तु किंचित अष्टांग योग साधना पूर्वकं बुद्धेः सत्वगुणस्य उद्रेकं कृत्वा बुद्धौ वयं सात्विकं यदा जीवनम् आचरामः निश्चयेन ईश्वरस्य योजना अस्माभिः ज्ञायते तदनुगुणं वयं चिन्तनं वा कर्तुं शक्नुमः। स्वामी विवेकानन्दस्य पिताजी विश्वनाथ भट्टाचार्यः सः स्वकीयस्य गृहस्य सर्वाणि अपि वस्तूनि जनान् आहूय यस्मै यत् रोचते यस्मै यद् आवश्यकं तत् स्वीकरोतु इति स्वतन्त्रं सर्वेषां कृते आह्वानं कृतवान्। जनाः आगताः यस्मै यत् अरोचत् तत्तत् गृहस्य वस्तु स्वीकृत्य सः जनः गच्छन् आसीत्। एवं समग्रस्य ग्रामस्य जनाः आगत्य मम गृहस्य सर्वाणि वस्तूनि नयन्तः सन्ति। एवं रूपं यदा विवेकानन्दः दृष्टवान् तदा स्वपितुः समीपम् आगत्य प्रश्नं करोति, भो पितः, भवान् तु गृहस्य सर्वाणि अपि वस्तूनि एतेषां कृते वितीर्णवान्, सर्वमपि वस्तुजातं वितरणं करोति, मम कृते किम्? अर्थात् गृहस्य सर्वाणि वस्तूनि अन्येषां कृते चेत् मम जीवन निमित्तं यद् आवश्यकम् अस्ति तत्तु किमपि अवशिष्टं नास्ति, मम विषये भवान् किं चिन्तितवान्? तदा स्वामिनः विवेकानन्दस्य पिता तम् उक्तवान्, गत्वा दर्पणं पश्यतु। एकमेव उत्तरं दत्तवान्। नरेन्द्रः तदा बाल्यकालः आसीत्। सः चिन्तितवान् दर्पणं पश्यतु इति किम् उत्तरं पितुः आगतं, परन्तु तस्य पितुः वचने विश्वासः। पितुः वचनं श्रुत्वा दर्पणस्य सम्मुखे स्थित्वा स्वीयं मुखं व्यक्तित्वं पश्यन् आसीत्। पश्यन् पश्यन् तस्य बुद्धौ स्फुरितम्, अहो मम पित्रा एतादृशं व्यक्तित्वं दत्तमस्ति, एतेन व्यक्तित्वेन एतेन पौरुषेण मया मम जीवनस्य कृते यत् आवश्यकं तत् साधनीयम्। अर्थात् मया स्वयं पौरुषेण पराक्रमेण मम जीवने यद् आवश्यकं तत् सम्पादनीयम् इति पितुः सांकेतिकम् उत्तरम् आसीत्। तथैव आचार्यं चाणक्यं कोऽपि पृष्टवान्, भवान् तु साक्षात् राज्ञः निर्माणं कर्तुं समर्थः, एकस्य राज्यस्य राजा अपि निर्माणं कर्तुं भवतः सामर्थ्यम् अस्ति, तथापि भवान् अरण्ये वने एवं कष्टसाध्यं जीवनं किमर्थं करोति? भवान् राज्यस्य सुखं वैभवं कथं न भोगं करोति? तदा चाणक्यस्य एकमेव वचनम् एकमेव उत्तरं, मदायत्तं तु पौरुषम्, मत्कृते तु भगवता केवलं पौरुषम् एव दत्तम्। भगवता प्रदत्तं पौरुषं यत् अस्ति, पौरुषत्वं, तेन मया मम जीवनस्य सुखं, मार्गः, वैभवम्, ऐश्वर्यं सर्वं सम्पादनीयम् इति चाणक्यस्य वचनं। वयमपि तादृशं चिन्तनं कर्तुं शक्नुमः। मम भाग्ये तु भगवान् पौरुषं दत्तवान् अस्ति, पौरुषत्वम् अस्ति,
पुरुषार्थम अहम पौरुषस्य प्रयोगं कृत्वा स्वीयं जीवनं निष्कंटकं सार्थकं च करोमि। तर्हि प्रश्नः उदेति, मम जीवने भगवतः का योजना स्यात्? अहं मम जीवनस्य उपयोगं सदुपयोगं वा कथं वा कुर्यां? तदा एक लघु प्रसंगः, खाद्यपदार्थः अन्नं चणकः, तस्य कश्चन प्रश्नः अस्ति मानवस्य कृते। तं प्रश्नं यदि अत्र वयं चिन्तयामः, निश्चयेन अद्यतन विषयस्य अर्थः लभ्यते। चणकः, चना, मानवं वदति, भो मानव, मम जीवनं पश्यतु। यदा अहम् अन्नरूपेण भवामि तदा विविधप्रकारकं भोज्यपदार्थं निर्माणं कृत्वा जनाः रसास्वादनं कुर्वन्ति। अर्थात् चणकस्य भर्जनं, चणकं जले स्थापयित्वा खादनं, चणकस्य शाकनिर्माणं, चणकस्य चूर्णं, चणकस्य सत्तु, एवं विविधप्रकारकं भोज्यपदार्थं चणकद्वारा निर्मीयते। मम एतादृशं जीवनम् अस्ति। यदा अहं बीजरूपेण कृषिक्षेत्रे, कृषकः यदा मम वपनं करोति बीजरूपेण, तदा भूम्याः अधोभागे ये लघु लघु कीटाः, कृमयः सन्ति, ते कीटाः मम शरीरस्य भक्षणं कृत्वा स्वकीयजीवनस्य पालनं कुर्वन्ति। यदा मम शरीरस्य अंकुरणं भवति तदा तद अंकुरं खादित्वा कीटाः, पतंगाः स्वकीयजीवनस्य पालनं कुर्वन्ति। अनन्तरं यदा मम शरीरे पर्णाः आगच्छन्ति, पर्णानां भक्षणं कृत्वा, सस्यानां भक्षणं कृत्वा बहवः कीटाः स्वकीयजीवनस्य पालनं कुर्वन्ति। यदा मम शरीरे हरितं फलम् आगच्छति, हरितः चणकः आगच्छति, तदा अपि मानवः स्वकीय स्वाद निवारणार्थं मम हरित चणकस्य भक्षणं करोति। यदा मम शरीरं पुष्टं भवति तदा मानवः मम कृषिक्षेत्रात् आनीय गृहे स्थापनं करोति। यदा गृहे स्थापयति तदा अपि भगवतः गणेशस्य वाहनं मूषकः मम भक्षणं कृत्वा स्वकीय जीवन पालनं करोति। एवं च मम शरीरस्य प्रत्येकम् अंगं गोवंशस्य जीवन चालनाय भोज्य पदार्थः भवति। अनन्तरं एकैकं कालमपि मम पश्यतु, मम जीवनस्य प्रत्येकः कालखण्डः समाजनिमित्तम् अस्ति। मम शरीरस्य प्रत्येकम् अंगं समाजनिमित्तम् अस्ति। हे मानव, भवतः जीवनस्य कः कालः समाजनिमित्तं? भवतः शरीरस्य किम् अंगं समाजनिमित्तं? एतादृशः प्रश्नः यदा चणकेन क्रियते, वयं मानवाः यदि एतस्य प्रश्नस्य उत्तरं यदि प्राप्नुयाम, निश्चयेन भगवान् अस्माकं कृते कामपि योजनां कृतवान् अस्ति। तस्यां योजनायां वयम् अग्रे सरामः। भगवतः इच्छया, ईश्वरस्य इच्छया अस्मिन् जन्मनि अस्माकं सम्बन्धः संस्कृतेन सह जातः। संस्कृतं साक्षात् देवी, साक्षात् शक्ति स्वरूपा माता अस्ति। तस्याः संस्कृत मातुः पुत्राः वयं, तया सह सम्बन्धः जातः। वर्तमान काले संस्कृत मातुः यादृशी स्थितिः अस्ति, या दशा अस्ति, कदाचित् संस्कृत मातुः तां दशाम् एव सम्यक् कर्तुं, तस्याः सेवां कर्तुं, तस्याः दिनं सुदिनं कर्तुम् एव भगवान् अस्मान् एतस्मिन् काले प्रेषितवान् अस्ति। एवं
अस्माकं सात्विक बुद्धौ भगवतः योजनायाः किंचित स्फुरणं भवति। भगवान विशेष योजनया कलियुगे संस्कृतेन सह अस्माकं संबंधं स्थापितवान् अस्ति। करणीयं किं? संस्कृत मातुः यत् वर्तमान दृश्यं या स्थितिः तस्याम् अस्माभिः स्वीय योगदानं कृत्वा संस्कृत मातुः चित्रं सम्यक् करणीयम्। मम जीवन काले संस्कृतस्य या दशा अस्ति ततः उत्तरोत्तरं संस्कृत भाषायाः संस्कृते निबद्धानां ग्रन्थानां संस्कृते निबद्धानां शास्त्राणां संस्कृते निबद्धानां संस्कृतीनाम् अस्माभिः उत्तरोत्तरं विकासः प्रचारः प्रसारः करणीयः। तेन पुनरपि भारतीय सभ्यता संस्कृतेः उज्जीवनं भवेत्। पुनरपि तेषां भारतीय जीवन आदर्शाणां प्रासंगिकता जीवने समाज जीवने राष्ट्र जीवने च भारतीयानां पुरुषाणां जीवन मूल्यानां पुनरपि सुगन्धः प्रसरेत्। जनाः तदनुगुणं जीवनं कुर्युः। अर्थात् वर्तमान काले भगवान मह्यं यत् जीवनं दत्तवान् संस्कृतेन सह सम्बन्धं कारितवान् तर्हि अस्ति किंचित् विशिष्टं कार्यं करणीयं यत् ईश्वरस्य इच्छा अस्ति। सा का? संस्कृतस्य सेवा, संस्कृत मातुः सेवा। केन प्रकारेण करणीयम्? असंख्य कार्याणि सन्ति। सामर्थ्यमपि अस्माकम् असीमितम् अस्ति। सामर्थ्य विषये रोदनं नास्ति। वयं पौरुष संपन्नाः संस्कृत मातुः पुत्राः। वर्तमान युगे यथा मम जीवनम् अस्ति यस्मिन् जीवने अहं स्वच्छन्दतया स्वतन्त्रतया शक्ति संपन्नः ज्ञान संपन्नः ज्येष्ठानां संस्कृत विदुषां संपर्के अस्मि। अहं संस्कृत मातुः दिनं यथा सुन्दरं स्यात् संस्कृत मातुः स्वरूपं चित्रं यथा सुन्दरं स्यात् तन्निमित्तं यत् करणीयं भवति तत् सर्वं करोमि। आगामी भविष्यम् एवं न वदेत् यत् भवतां जीवन काले एव संस्कृतस्य अंतिम यात्रा आरब्धा। भवन्तः स्वसम्मुखे एव संस्कृतस्य शवयात्रां दृष्टवन्तः, किमपि न कृतवन्तः। तादृशं दुर्दिनं तादृशं दुर्वचनं श्रोतुम् अस्माकं जीवने अवसरः न आगच्छेत्। अतः इदानीमेव कालः अस्माभिः संस्कृत मातुः सेवा निमित्तं कश्चन कालः निष्कासनीयः, किंचित् सामर्थ्यं समर्पणीयम्, येन संस्कृतस्य चित्रं सुन्दरं स्यात्, अपयशः न भवेत्। सर्वदा संस्कृतस्य कीर्ति पताका आकाशस्य उत्तुंगे स्यात्। जापान देशे अत्यंत प्रसिद्ध कार कंपनी टोयोटा, तस्मिन् कंपनी मध्ये बहवः कर्मचारिणः कार्यं कुर्वन्ति स्म। तदा एतावत् समर्थ विश्वयुद्धस्य अनन्तरं जापाने दारिद्र्यमपि अस्ति, परन्तु तत्रत्य नागरिकाः राष्ट्रस्य उत्कर्षनिमित्तं कीदृशा दत्तचित्ताः आसन् तेषाम् एक लघु घटनां वदामि। टोयोटा कंपनी मध्ये कर्मचारिणः कार्यं कुर्वन्ति स्म। प्रतिदिनं द्विचक्रिकायानेन साइकिल द्वारा 7-8 जनाः गणं कृत्वा गृहतः कंपनी कार्यशाला निमित्तं गच्छन्ति स्म, निर्माणशाला निमित्तं गच्छन्ति स्म। प्रतिदिनं समयेन प्राप्तव्यम् इति कृत्वा जापान देशस्य एका प्रकृतिः अनुशासनपालनं समयपालनं तेषां रक्तकणेषु अस्ति। एवं 7-8 जनाः मिलित्वा कंपनी गच्छन्तः आसन्। तेषु एकः कर्मचारी साइकिल यानं स्थगयति, मार्गस्य पार्श्वे साइकिल यानं स्थापयति, अवतीर्य तस्य कार्यानस्य सम्मुखे गत्वा सः कर्मचारी
कार्यानस्य अग्रभागे यत् काचकं भवति तस्य काचकस्य उपरि वृष्टिजलं स्वच्छं कर्तुम् एकं वाइपर भवति। तस्मिन् वाइपर मध्ये किञ्चित् रबर भवति, येन रबर माध्यमेन काचकस्य जलं स्वच्छं भवति। द्रष्टा चालकः सुखेन मार्गं द्रष्टुं शक्नोति। तद् वाइपर मध्ये विद्यमानं यत् रबर आसीत् तद् केनचित् कारणेन बहिः आगतम् आसीत्। सः कर्मचारी साइकिल तः अवतीर्य कार्यानस्य समीपं गत्वा तस्य वाइपर रबर पुनः अन्तः सम्यक् कृत्वा साइकिल आरुह्य यात्राम् आरब्धवान्। तदा तस्य मित्राणि पृष्टवन्तः, भवान् किमर्थं स्थगितः, किं कर्तुं गतः? तदा सः वदति, पश्यतु तत् कार्यानम् अहं यस्मिन् कंपनी मध्ये कार्यं करोमि, टोयोटा कंपनी, तत् टोयोटा कंपनी कार्यानम् आसीत्। तस्य कार्यानस्य अग्रभागस्य वृष्टिजलनिवारकस्य वाइपर यन्त्रस्य रबर भागः बहिः आगतः आसीत्। अकस्मात् यदि कार्यानस्य स्वामी तद् वाइपर यदि चालयति तत्र विद्यमानं यत् लौहभागः, तेन लौहभागेन संपूर्ण काचके रेखा अभविष्यत्, स्क्रैच अभविष्यत्, काचकं नष्टम् अभविष्यत्। तेन मम कंपनी टोयोटा कार कंपनी विषये अपयशः अभविष्यत्। मम जानकारी, मम ज्ञाने, मम संज्ञाने यदि एतादृशी घटना अभविष्यत् तर्हि धिक् अस्ति मम जीवनस्य। अहं यस्मिन् कंपनी मध्ये कार्यं करोमि तस्य कंपनी कार्यानस्य अपयशः भवेत्, तद् अहं कदाचित् सोढुं नैव शक्नोमि इति कृत्वा अहं गत्वा तस्य वाइपर रबर सम्यक् कृतवान्। घटना लघ्वी परन्तु अस्मत् सम्बद्धा अपि। किम् अस्माकं जीवनकाले मम संस्कृतमातुः चित्रं विकृतं स्यात्, अहं यदि किमपि कर्तुं न शक्तवान् तर्हि मम जीवने सा ग्लानि सततं तिष्ठेत्। सुखेन अस्माकं जीवने कदापि सौख्यं न आगच्छेत्, सुखेन जीवनं न शक्येत्। किमर्थं? मम जीवनकाले मम संज्ञाने एव संस्कृतस्य महती हानिः जाता, संस्कृतस्य पठन पाठन परंपरायाः हानिः जाता, संस्कृतस्य या परंपरा तस्यां परंपरायां छात्राणाम् अभावः, शिक्षणकर्तॄणाम् अभावः, विविध शास्त्राणां संरक्षणाय जनानाम् अभावः, जनानां प्रेरणं कर्तुं न शक्तवान्। कतिचन बालानां संग्रहणं कृत्वा तत्तत् शास्त्रं पठितुम् अहं प्रेरणां न कृतवान्। एवं एतत् सर्वमपि मम जीवनकाले एव जातम् इति कृत्वा मम मनसि महत् दुःखं भवितुमर्हति। अहं तस्मात् आत्मानं मोचयितुं नैव शक्ष्यामि। अतः मम संज्ञाने यदि आगतं संस्कृतमातुः चित्रम् एतादृशम् अस्ति, तस्य पठितारः न सन्ति, छात्राः न लभ्यन्ते, छात्राणां कृते प्रेरकः न लभ्यते। छात्राः सन्ति, बहवः पठितुं वाञ्छन्ति, परन्तु अस्मत्सदृशाः ज्येष्ठाः ये संस्कृतस्य महत्त्वं जानन्ति, संस्कृतसेवकाः मित्राणि, ते गत्वा यदि प्रेरणं कुर्युः, निवेदनं कुर्युः अभिभावकानां समीपे, संस्कृतमातुः दशा तस्य संस्कृतस्य जन्मभूम्यां भारते यत्र गीतायाः गानं संस्कृतेन जातं, रामायण महाभारत काव्यस्य लेखनं संस्कृतेन जातं, वेदानां पुराणानां लेखनं संस्कृतेन जातं, तादृश संस्कृतस्य जन्मभूम्यां भारतभूम्यां भारते एव संस्कृतस्य एतादृशी स्थितिः अस्ति। वयं यदि मिलित्वा किञ्चित् योजनापूर्वकं कार्यं कुर्मः, तत् संस्कृतस्य रक्षणाय, पठनपाठनाय वा तस्य शास्त्ररक्षणाय, शास्त्रस्य पठनाय, शास्त्रं पठितुं जिज्ञासूनां छात्राणां निर्माणाय यदि वयं किञ्चित् कालं निष्कासयामः,
धैर्यं कृत्वा संकोचं निष्कास्य मनसः यत् दौर्बल्यम् अस्माकं संकोचः, अपरं दौर्बल्यं समयाभावः, तृतीयं दौर्बल्यं कल्पना दौर्बल्यं, चतुर्थं दौर्बल्यम् उत्साहस्य दौर्बल्यम्। अतः यथा भगवता श्रीकृष्णेन अर्जुनः सूचितः, हृदयस्य दौर्बल्यं त्यक्त्वा उत्तिष्ठ, इदानीमेव कार्यं कर्तुं योग्यः अवसरः। अहं चिन्तयामि भगवता अस्मिन् जीवने अस्मिन् काले संस्कृतेन सह मम सम्बन्धं यत् कारितवान्, तस्य सम्बन्धस्य पृष्ठतः भगवतः काचित् विशिष्टा योजना अस्ति। सः एतामेव योजनां कृतवान् यत् एषः अमुकः एतस्मिन् काले कलियुगे, कलियुगाब्दे, कलिप्रथमचरणे, आर्यावर्ते, जम्बूद्वीपे सर्वं वयं रटामः वदामः। तन्निमित्तं दायित्वं किम्, उत्तरदायित्वं किं, कार्यबोधः, दायित्वबोधः किं, कः? तर्हि एष एव येन माध्यमेन यया संस्कृतभाषया संकल्पस्य मन्त्रः वर्तमानकालपर्यन्तम् आगतः, यया संस्कृतभाषया सत्यनारायणव्रतकथा, गीता, पुराण, उपनिषदां ज्ञानगङ्गायाः प्रवाहः वर्तमानकालपर्यन्तम् आगतः, तस्य प्रवाहस्य भाषा, तस्य अनुष्ठानस्य भाषा, तस्य विज्ञानस्य भाषा, ज्ञानस्य भाषा, चरित्रस्य भाषा, मानवस्य उत्कर्षस्य निःश्रेयसः भाषा संस्कृतं। तेन संस्कृतेन सह अहं सम्बद्धः अस्मि, अहमपि दायित्ववान् अस्मि। भगवान् मम कृते योजनां कृतवान् अस्ति, संस्कृतकार्यं करोतु। अपरं किमपि न स्फुरति, प्रतिदिनं कतिचन वाक्यानि संस्कृतेन वदामि। अहं संस्कृतेन एव यदि व्यवहारं कुर्यां, मम नाम सञ्जीवः, भवतः नाम किम्, अत्र आगच्छतु, तत्र पश्यतु, किं खादति, भोजनं करोतु, जलं पिबतु, चायम् आवश्यकं, स्वास्थ्यं कुशलं, हरि ओम्, नमस्कारः, किम् एते शब्दाः, एतद् निमित्तं शीर्षासनं करणीयं नैव। अतीव सरलाः शब्दाः, दैनिके उपयोगे मातृभाषया राष्ट्रभाषया अपि वयम् एतेषां शब्दानां प्रयोगं कुर्मः। परन्तु तत्र यदि संस्कृतस्य स्निग्धतां, स्नेहं, घृतं यदि तस्यां राष्ट्रभाषायां योजयामः, तर्हि यथा सामान्यरोटिकातः विशिष्टरोटिका, भोजनयोग्यरोटिकां कर्तुं घृतं लेपयामः, तथैव सामान्य बोलचाल भाषा यत् अस्ति अस्माकं मातृभाषा अथवा राष्ट्रभाषा, तस्यां भाषायां संस्कृतस्य किञ्चित् घृतलेपनं कुर्मः, भाषा अस्माकं दिव्या भविष्यति। संस्कृतभाषया यदा व्यवहारं कुर्मः, अस्माकं विषये समाजे अपि एकं सुन्दरं चित्रं भवति। सः संस्कृतं वदति, तस्य जीवने संस्कृतम् अस्ति, अर्थात् सुसंस्कृतः व्यवहारः, सुसंस्कृतं चिन्तनं, सुसंस्कृतं चरित्रम्, एवं अन्यत् सर्वम् अपि साधयितुम् एकमेव सरलं साधनं संस्कृतेन सम्भाषणं। तेन केवल संभाषण माध्यमेन संस्कृतमातुः जीवनस्य रक्षणाय एका इष्टिका, संस्कृतमातुः भव्यमन्दिर निर्माणाय एका इष्टिका मम एकेन संस्कृतेन संभाषणेन भवितुं शक्नोति। बहु कठिनं, बहु श्रमसाध्यं किमपि न, मनसः संकल्पः आवश्यकः। अहं भगवता प्रेषितः, संस्कृतेन सम्बद्धः, संस्कृतं पठामि, संस्कृतेन जीवामि, निश्चयेन तस्याः संस्कृतभाषायाः रक्षणाय मम कृते किञ्चित् दायित्वम्, उत्तरदायित्वं भगवता प्रदत्तमस्ति। मम कृते काचित् योजना भगवता कृता अस्ति। तां योजनां, भगवतः योजनां साकारीकर्तुं मया संस्कृतमातुः सेवा करणीया। तत् संस्कृतेन सम्भाषणं कृत्वा कर्तुं शक्नुमः। कतिचन छात्रान् संस्कृतं पठतु इति प्रेरयित्वा कर्तुं शक्नुमः। कतिचन बालान् संस्कृतं संस्कृतेन पठितुम् आग्रहं करोतु इति उक्त्वा कर्तुं शक्नुमः।
कतिचन आचार्यान् संस्कृतकक्षायां संस्कृतं संस्कृतमाध्यमेन पाठयतु इति आग्रहं कर्तुं शक्नुमः। कतिचन जनेभ्यः लघु संस्कृतं वदतु पुस्तकं दत्वा संस्कृतं वदतु पञ्चवाक्यानि दूरवाणी द्वारा, यदा परस्परं मिलति तदा, गृहं प्रति अतिथि आगच्छति तदा, मार्गे कोऽपि मिलति तदा नमस्कारः, कथमस्ति, सर्वं कुशलं, किम् आवश्यकं, कुत्र गच्छति, किं करोति, किम् इच्छति, एतादृश लघु लघु इष्टिका द्वारा एव संस्कृत मातुः भव्य मंदिरस्य सुंदर मंदिरस्य नयन मनोहर सुंदर संस्कृत मंदिरस्य निर्माणं वयं कर्तुं शक्नुमः। तन्निमित्तमेव एतस्मिन् युगे भगवता वयं प्रेषिताः। मम जीवने मया संस्कृतम् इतर किमपि कार्यं यदा चिन्त्यते तदा तत्र संस्कृतस्य हितं किं, संस्कृताय अत्र किम् इति अन्येषाम् उपरि अपेक्षां विना, अर्थात सर्वकारः न करोति, ते न कुर्वन्ति, एवं आवश्यकं नास्ति कः किं न करोति, कः किं करोति, केन करणीयम् इति चिन्तनस्य अपेक्षया अहं किं कर्तुं शक्नोमि, अहं संस्कृताय किं वा साधयितुं शक्नोमि। अहम् एकाकी, मम पौरुषं तथा अस्ति, अहं स्वकीय पौरुषस्य पराक्रमस्य परिचयं प्रदाय संस्कृत मातुः नयन मनोहर सुंदर चित्र निर्माणं कुर्याम, येन विश्वस्य गगने पुनरपि वेद मंत्राणां संचारः घोषः ध्वनितरंगः प्रसरेत्, येन भारतीय सभ्यता संस्कृति पुनरपि समाजे उज्जीविता भवेत्, पुनरपि गृहे गृहे संस्कृतस्य वाक्यानां वाचनं भवेत्, पुनरपि गृहे गृहे बालाः मुग्धतया सरलेन संस्कृतेन मात्रा पित्रा सह वार्तां कुर्युः, येन सरलेन संस्कृतेन क्रीडाङ्गणे बालाः सरलेन संस्कृतेन क्रीडां कुर्युः, येन सरलेन संस्कृतेन भारतस्य कृषकाः कृषिक्षेत्रे वृषभेण सह अपि सरलेन संस्कृतेन सह वार्तालापं कुर्युः, येन सरलेन संस्कृतेन माता रात्रिकाले प्रेङ्खागीतं सरलेन संस्कृतेन गायेत्, येन सरलेन संस्कृतेन आपणिकः व्यापारी ग्राहकेण सह संपर्कं कुर्यात्, येन सरलेन संस्कृतः सरल जनजीवनस्य उद्धरणं यथा भवेत्, उद्धारः यथा भवेत्, तेन संस्कृतेन संभाषणं कृत्वा ज्ञानपरम्परायाः परिचयं दत्वा अहमपि संस्कृतेन संभाषणं करोमि, अहमपि संस्कृतमातुः पुत्रः, संस्कृतसेवा निमित्तं संस्कृतेन संभाषणं करोमि, अहमपि कतिचन जनान् प्रेरयामि संस्कृतकार्यं कर्तुम् आगच्छतु, 10 जनान् पाठयतु, स्वयं पठतु, अन्यान् पाठयतु, पाठनार्थं पठतु, स्वयं पठति चेत् अन्यान् पाठयति, अन्यान् पाठनीयं चेत् स्वयं पठति। एवं पठनस्य पाठनस्य यः क्रमः तत् जीवने आनीय अहमपि स्वीयं जीवनं संस्कृताय जीवितवान् इति ससन्तोषं जीवनस्य यात्रां कर्तुं शक्नुयाम्। भगवता प्रदत्तस्य सामर्थ्यस्य बुद्धेः बलस्य संस्कृतमातुः सेवानिमित्तं प्रयोगं कुर्याम्। अतः अहं चिन्तयामि मनसि एकः संकल्पः स्यात्, संस्कृतमातुः यथा स्थितिः अस्ति अहं संस्कृताय सिद्धः अस्मि, अहं संस्कृताय कार्यं कर्तुम् उद्युक्तः अस्मि, अहं संस्कृताय समयं दातुं सिद्धः अस्मि, अहं संस्कृताय धनं दातुं सिद्धः अस्मि, अहं संस्कृताय मम जीवने यदस्ति तद् दातुम् उद्युक्तः सहर्षं सिद्धः अस्मि। एतादृशः संकल्पशक्ति, एतादृशी संकल्पशक्ति मनसि आगच्छेत् तद्निमित्तं भगवन्तं विश्वनाथं प्रणम्य अहं स्वीयं वचनं विरमामि। यद् योग्यं यद् अपेक्षितं ज्ञातं स्यात्, अनुभूतं स्यात् तत्सर्वं ग्राह्यं, यद् अयोग्यं अप्रियं तत् कृपया मम कृते त्यज्यतां। क्षमापूर्वकं यत् अप्रियं स्यात् अथवा
भवताम् अरुचिकरं स्यात् तत् त्यजन्तु, यदि कश्चन भागः रुचिकरः स्यात् तत् स्वीक्रियताम् इति निवेदनपूर्वकं वदतु संस्कृतं, जयतु भारतम्। नमस्कारः।